ॐ श्री गणेशाय नमः। श्री भगवती कुलदेवी स्तोत्रम्। जय भगवती देवी नमो वरदे, जय पाप विनाशिनी बहुफल दे। जय शुंभ निशुंभ कपाल धरे, प्रणमामि तु देवी नराति हरे। जय चंद्र दिवाकर नेत्र धरे, जय पावक भूषित वक्त्र वरे। जय भैरव देह नीलीन परे, जय अंधक दैत्य विशोष करे। जय महिष विमर्दिनी शूल करे, जय लोक समस्तक पाप हरे। जय देवी पितामह विष्णुनुते, जय भास्कर शक्र शिरोवनते। जय षण्मुख सायुध ईशनुते, जय सागर गामिनी शम्भुनुते। जय दुख दरिद्र विनाश करे, जय पुत्र कलत्र विवृद्धि करे। जय देवी समस्त शरीर धरे, जय नाक विदर्शिनी दुख हरे। जय व्याधि विनाशिनी मोक्ष करे, जय वाञ्छित दायिनी सिद्धि वरे। एतद्व्यासकृतं स्तोत्रं यः पठेन्नियतः शुचिः, ग्रही वा शुद्धभावेन प्रीता भगवती सदा। श्री महालक्ष्मी स्तोत्रम्। इन्द्र उवाच। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते, शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी, सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे देवी सर्वदुष्टभयङ्करी, सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी, मन्त्रपूते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी, योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे, महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासन स्थिते देवी परब्रह्मस्वरूपिणी, परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते, जगद्स्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः, सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं, द्विकालं यः पठे नित्यं धनधान्यसमन्वितः, त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं, महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। जय भगवती देवी नमो वरदे। जय पाप विनाशिनी बहुफल दे। जय शुंभ निशुंभ कपाल धरे। प्रणमामि तु देवी नराति हरे। जय चंद्र दिवाकर नेत्र धरे। जय पावक भूषित वक्त्र वरे। जय भैरव देह नीलीन परे। जय अंधक दैत्य विशोष करे। जय महिष विमर्दिनी शूल करे। जय लोक समस्तक पाप हरे। जय देवी पितामह विष्णुनुते। जय भास्कर शक्र शिरोवनते। जय षण्मुख सायुध ईशनुते। जय सागर गामिनी शंभुनुते। जय दुख दरिद्र विनाश करे। जय पुत्र कलत्र विवृद्धि करे। जय देवी समस्त शरीर धरे। जय नाक विदर्शिनी दुख हरे। जय व्याधि विनाशिनी मोक्ष करे। जय वाञ्छित दायिनी सिद्धि वरे। एतद्व्यासकृतं स्तोत्रं यः पठेन्नियतः शुचिः ग्रही वा शुद्धभावेन प्रीता भगवती सदा। श्री महालक्ष्मी स्तोत्रम्। इन्द्र उवाच। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे देवी सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रपूते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासन स्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर् महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगद् स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः। त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। जय भगवती देवी नमो वरदे। जय पाप विनाशिनी बहुफल दे। जय शुंभ निशुंभ कपाल धरे प्रणमामि तु देवी नराति हरे। जय चंद्र दिवाकर नेत्र धरे जय पावक भूषित वक्त्र वरे। जय भैरव देह नीलीन परे जय अंधक दैत्य विशोष करे। जय महिष विमर्दिनी शूल करे जय लोक समस्तक पाप हरे। जय देवी पितामह विष्णुनुते जय भास्कर शक्र शिरोवनते। जय षण्मुख सायुध ईशनुते जय सागर गामिनी शंभुनुते। जय दुख दरिद्र विनाश करे जय पुत्र कलत्र विवृद्धि करे। जय देवी समस्त शरीर धरे जय नाक विदर्शिनी दुख हरे। जय व्याधि विनाशिनी मोक्ष करे जय वाञ्छित दायिनी सिद्धि वरे। एतद्व्यासकृतं स्तोत्रं यः पठेन्नियतः शुचिः ग्रही वा शुद्धभावेन प्रीता भगवती सदा। श्री महालक्ष्मी स्तोत्रम्। इन्द्र उवाच। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे देवी सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रपूते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासन स्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर् महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगद् स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः। त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। जय भगवती देवी नमो वरदे जय पाप विनाशिनी बहुफल दे। जय शुंभ निशुंभ कपाल धरे प्रणमामि तु देवी नराति हरे। जय चंद्र दिवाकर नेत्र धरे जय पावक भूषित वक्त्र वरे। जय भैरव देह नीलीन परे जय अंधक दैत्य विशोष करे। जय महिष विमर्दिनी शूल करे जय लोक समस्तक पाप हरे। जय देवी पितामह विष्णुनुते जय भास्कर शक्र शिरोवनते। जय षण्मुख सायुध ईशनुते जय सागर गामिनी शम्भुनुते। जय दुख दरिद्र विनाश करे जय पुत्र कलत्र विवृद्धि करे। जय देवी समस्त शरीर धरे जय नाक विदर्शिनी दुख हरे। जय व्याधि विनाशिनी मोक्ष करे जय वाञ्छित दायिनी सिद्धि वरे। एतद्व्यासकृतं स्तोत्रं यः पठेन्नियतः शुचिः ग्रही वा शुद्धभावेन प्रीता भगवती सदा। श्री महालक्ष्मी स्तोत्रम्। इंद्र उवाच। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे देवी सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रपूते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासन स्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर् महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगद्स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः। त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। जय भगवती देवी नमो वरदे जय पाप विनाशिनी बहुफल दे। जय शुंभ निशुंभ कपाल धरे प्रणमामि तु देवी नराति हरे। जय चंद्र दिवाकर नेत्रधरे जय पावक भूषित वक्त्रवरे जय भैरव देह नीलीन परे जय अंधक दैत्य विशोष करे। जय महिष विमर्दिनी शूल करे जय लोक समस्तक पाप हरे। जय देवी पितामह विष्णुनुते जय भास्कर शक्र शिरोवनते। जय षण्मुख सायुध ईशनुते जय सागर गामिनी शम्भुनुते। जय दुःख दरिद्र विनाश करे जय पुत्र कलत्र विवृद्धि करे। जय देवी समस्त शरीर धरे जय नाक विदर्शिनी दुख हरे। जय व्याधि विनाशिनी मोक्ष करे जय वाञ्छित दायिनी सिद्धि वरे। एतद्व्यासकृतं स्तोत्रं यः पठेन्नियतः शुचिः ग्रही वा शुद्धभावेन प्रीता भगवती सदा। श्री महालक्ष्मी स्तोत्रम्। इन्द्र उवाच। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे देवी सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रपूते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासन स्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगद्स्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः। त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। जय भगवती देवी नमो वरदे जय पाप विनाशिनी बहुफल दे। जय शुंभ निशुंभ कपाल धरे प्रणमामि तु देवी नराति हरे। जय चंद्र दिवाकर नेत्रधरे। जय पावक भूषित वक्त्रवरे। जय भैरव देह नीलीन परे। जय अंधक दैत्य विशोष करे। जय महिष विमर्दिनी शूल करे। जय लोक समस्तक पाप हरे। जय देवी पितामह विष्णुनुते। जय भास्कर शक्र शिरोवनते। जय षण्मुख सायुध ईशनुते। जय सागर गामिनी शम्भुनुते। जय दुख दरिद्र विनाश करे। जय पुत्र कलत्र विवृद्धि करे। जय देवी समस्त शरीर धरे। जय नाक विदर्शिनी दुख हरे। जय व्याधि विनाशिनी मोक्ष करे। जय वाञ्छित दायिनी सिद्धि वरे। एतद्व्यासकृतं स्तोत्रं यः पठेन्नियतः शुचिः ग्रही वा शुद्धभावेन प्रीता भगवती सदा। श्री महालक्ष्मी स्तोत्रम्। इंद्र उवाच। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे देवी सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रपूते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासन स्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगद्स्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः। त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। जय भगवती देवी नमो वरदे। जय पाप विनाशिनी बहुफल दे। जय शुंभ निशुंभ कपाल धरे। प्रणमामि तु देवी नराति हरे। जय चंद्र दिवाकर नेत्र धरे। जय पावकभूषितवक्त्रवरे जय भैरव देह नीलीन परे जय अंधक दैत्य विशोष करे जय महिष विमर्दिनी शूल करे जय लोक समस्तक पाप हरे जय देवी पितामह विष्णुनुते जय भास्कर शक्र शिरोवनते जय षण्मुख सायुध ईशनुते जय सागर गामिनी शम्भुनुते जय दुःख दरिद्र विनाश करे जय पुत्र कलत्र विवृद्धि करे जय देवी समस्त शरीर धरे जय नाक विदर्शिनी दुःख हरे जय व्याधि विनाशिनी मोक्ष करे जय वाञ्छित दायिनी सिद्धि वरे। एतद्व्यासकृतं स्तोत्रं यः पठेन्नियतः शुचिः ग्रही वा शुद्धभावेन प्रीता भगवती सदा। श्री महालक्ष्मी स्तोत्रम्। इन्द्र उवाच। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे देवी सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रपूते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासन स्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर्महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगद्स्थिते जगन्मातर्महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। जय भगवती देवी नमो वरदे जय पाप विनाशिनी बहुफल दे जय शुंभ निशुंभ कपाल धरे प्रणमामि तु देवी नराति हरे जय चंद्र दिवाकर नेत्र धरे जय पावक भूषित वक्त्र वरे। जय भैरव देह नीलीन परे। जय अंधक दैत्य विशोष करे। जय महिष विमर्दिनी शूल करे। जय लोक समस्तक पाप हरे। जय देवी पितामह विष्णुनुते। जय भास्कर शक्र शिरोवनते। जय षण्मुख सायुध ईशनुते। जय सागर गामिनी शम्भुनुते। जय दुख दरिद्र विनाश करे। जय पुत्र कलत्र विवृद्धि करे। जय देवी समस्त शरीर धरे। जय नाक विदर्शिनी दुख हरे। जय व्याधि विनाशिनी मोक्ष करे। जय वाञ्छित दायिनी सिद्धि वरे। एतद्व्यासकृतं स्तोत्रं यः पठेन्नियतः शुचिः ग्रही वा शुद्धभावेन प्रीता भगवती सदा। श्री महालक्ष्मी स्तोत्रम्। इन्द्र उवाच। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे देवी सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रपूते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासन स्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर् महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगद् स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः। त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा। जय भगवती देवी नमो वरदे। जय पाप विनाशिनी बहुफल दे। जय शुंभ निशुंभ कपाल धरे। प्रणमामि तु देवी नराति हरे। जय चंद्र दिवाकर नेत्र धरे। जय पावक भूषित वक्त्र वरे। जय भैरव देह नीलीन परे। जय अंधक दैत्य विशोष करे। जय महिष विमर्दिनी शूल करे। जय लोक समस्तक पाप हरे। जय देवी पितामह विष्णुनुते। जय भास्कर शक्र शिरोवनते। जय षण्मुख सायुध ईशनुते। जय सागर गामिनी शम्भुनुते। जय दुख दरिद्र विनाश करे। जय पुत्र कलत्र विवृद्धि करे। जय देवी समस्त शरीर धरे। जय नाक विदर्शिनी दुख हरे। जय व्याधि विनाशिनी मोक्ष करे। जय वाञ्छित दायिनी सिद्धि वरे। एतद्व्यासकृतं स्तोत्रं यः पठेन्नियतः शुचिः ग्रही वा शुद्धभावेन प्रीता भगवती सदा। श्री महालक्ष्मी स्तोत्रम्। इन्द्र उवाच। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे देवी सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रपूते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासन स्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर् महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगद्स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः। त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा।